जय माँ कुलदेवी। जब कुल में बिना कारण विघ्न आते हैं, कार्य बनते बनते रुक जाते हैं और रोग, ऋण, अपयश या पारिवारिक तनाव घर करने लगे, तो यह संकेत है कि हमारे कुल में कोई गुप्त विघ्न सक्रिय है। ऐसे समय में कुल देवी की शरण ही एकमात्र समाधान है। यह गुप्त कुल विघ्न नाशक स्तोत्र एक ऐसा मंत्र संरक्षण है जो कुल पर मंडरा रहे अदृश्य संकटों को समाप्त करता है। श्रद्धा और शुद्ध भाव से इसका श्रवण करें, कुल देवी स्वयं आगे आकर आपके कुल की रक्षा करेगी। श्री गुप्त कुल विघ्न नाशक स्तोत्रम्। ये विघ्नाः कुलमध्ये स्यो दृष्टा अदृष्टरूपिणः, ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः, सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः, ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा, नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे, कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं कर्मबन्धप्रदायकं, देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत्, स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं, तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्यो दृष्टा अदृष्टरूपिणः, ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः, सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः, ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा, नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे, कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं कर्मबन्धप्रदायकं, देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत्, स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं, तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्यो दृष्टा अदृष्टरूपिणः, ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः, सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च। कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं कर्मबन्धप्रदायकं देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत् स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्यो दृष्टा अदृष्टरूपिणः ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं कर्मबन्धप्रदायकं देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत् स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्यो दृष्टा अदृष्टरूपिणः ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं कर्मबन्धप्रदायकं देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत् स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं। तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्यो दृष्टा अदृष्टरूपिणः। ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः। सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च। कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः। ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा। नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे। कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं कर्मबन्धप्रदायकं। देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत्। स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं। तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्यो दृष्टा अदृष्टरूपिणः। ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः। सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च। कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः। ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा। नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे। कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं कर्मबन्धप्रदायकं। देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत्। स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं। तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्यो दृष्टा अदृष्टरूपिणः। ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः। सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च। कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः। ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा। नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे। कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं। कर्मबन्धप्रदायकं देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत् स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्युः दृष्टा अदृष्टरूपिणः ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयुक्तं कर्मबन्धप्रदायकं देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत् स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्युः दृष्टा अदृष्टरूपिणः ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयुक्तं कर्मबन्धप्रदायकं देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत् स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। ये विघ्नाः कुलमध्ये स्युः दृष्टा अदृष्टरूपिणः ते सर्वे नश्यन्तु नित्यं कुलदेव्याः प्रसादतः। गृहभेदं करोत्याशु यः सङ्कल्पविनाशकः सप्तवारं पठेदेनं नश्येत् स कुलविघ्नकः। ऋणरोगश्च दारिद्र्यं सन्ततिघात एव च कुलविघ्नस्य रूपाणि देवी नाशाय तान्यहम्। अज्ञातशत्रवो ये च कुलमूलविनाशकाः ते विनश्यन्तु सर्वेऽपि कुलचक्रप्रदोषकाः। गर्भदोषः प्रजाघातो मृत्युभीतिश्च दारुणा। नश्यन्तु देवी स्मरणात् कुलरक्षा समाहितात्। स्वप्नदोषा भयाक्रान्ता नश्यन्त्येन स्मृतिः परे। कुलदेव्याः मनोयोगे भवेत् निःशेषनाशनं। जन्मजदोषसंयोक्तं कर्मबन्धप्रदायकं। देवी त्वस्मरणात् सर्वं क्षयं याति न संशयः। कुलविघ्नैः परिवेष्टो यः नरः संसृतिं व्रजेत्। स्तोत्रस्य पठनेनाशो मोक्षमार्गं स गच्छति। यः पठेत् प्रयतः भक्त्या गुप्तविघ्ननिवारणं तं कुलं च सुतं राज्यं रक्षेयुर्गुप्तदेवताः। श्रीगुप्तकुलविघ्ननाशकस्तोत्रं श्रीकुलदेव्यार्पणमस्तु।